अथ अमरकोशः प्रथमकाण्डस्वर्गवर्गः। स्वरव्ययं स्वर्गनाका त्रिदिव त्रिदशालयाः सुरलोको द्यौ द्विवौ द्वे स्त्रियां क्लीबे त्रिविष्टपम् अमरा निर्जरा देवाः त्रिदशा विबुधासुराः सुपर्वाणः सुमनसः त्रिदिवेशा दिवौकसः आदितेया दिविषदो लेखा अदितिनन्दनाः आदित्या ऋभवो स्वप्नाः अमर्त्या अमृतान्धसः बर्हिर्मुखाः क्रतुभुजः गीर्वाणा दानवारयः बृन्दारका दैवतानि पुंसि वा देवता स्त्रियाम् आदित्या विश्ववसवः तुषिता भास्वरानिलाः महाराजिकसाध्याश्च रुद्राश्च गणदेवताः विद्याधरो अप्सरो यक्ष गन्धर्व किन्नराः पिशाचो गुह्यकसिद्धः भूतो अमी देवयोनयः असुरा दैत्यदैतेय धनुजेन्द्रारिदानवाः शुक्रशिष्यादितिसुताः पूर्वदेवा सुरद्विषः। सर्वज्ञः सुगतो बुद्धो धर्मराजस्तथागतः समन्तभद्रो भगवान् मारजिल्लोकजिज्जिनः षडभिज्ञो दशबलो अद्वयवादी विनायकः मुनीन्द्रश्रीघनशास्ता मुनिशाक्यमुनिः स्तुयः सशाक्यसिंह सर्वार्थः सिद्धशौथो धनिश्च सः गौतमश्चार्कबन्धुश्च मायादेवी सुतश्च सः ब्रह्मात्मभू सुरज्येष्ठः परमेष्ठी पितामहः हिरण्यगर्भो लोकेशः स्वयंभुश्चतुराननः धाताब्जयो निर्द्रुहिणः विरिञ्चिः कमलासनः स्रष्टा प्रजापतिर्वेधा विधाता विश्वसृड्विधिः।